important topic of girls' education. The name of the skit is Tamasoma Jyotirgamaya. भूमिका परिचयः। अहं सूत्रधारः। रमा दशवर्षीया बाला। सुमेधः रमायाः अग्रजः। जानकी रमायाः माता। राधा जानक्याः बालसखी। मेधा जानक्याः बालसखी। द्वितीयः सूत्रधारः। स्त्रियः समाजस्य आधारस्तम्भाः भवन्ति। संस्कृतस्य प्राचीनग्रन्थेषु यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इति उक्तमस्ति। वैदिककाले महिलाः शिक्षायाः धर्मस्य च अधिकारिण्यः आसन्। गार्गी मैत्रेयी इत्यादयः विदुषः समाजस्य प्रेरणा आसन्। किन्तु कालान्तरेण धार्मिकः सामाजिकबन्धनानि च स्त्रीणां जीवनं सीमितम् अकुर्वन्। तासां शिक्षायाः स्वतन्त्रविचारस्य च अधिकारः न्यूनः अभवत्। Women are the cornerstone of society. In the ancient text of Sanskrit, it is said, where women are honored, there the gods are pleased. In the Vedic era, women had the right to education and to follow the path of righteousness. Women like Gargi and Maitreyi were influential figures guiding society. However, with time, religions and other social restrictions limited the lives of women. Their access to education and right to independent thinking became significantly reduced. एवमत्र सर्वे स्थित्वा अपि अन्यत्र कतिपयस्थलेषु कन्यायाः शिक्षायाः विरोधः दृश्यते। केन कारणेन सः विरोधः अस्ति तं लघुप्रसङ्गेण पश्यामः। Here too, we see, though everyone is present, in some places there is still opposition to girls' education. What might be the reason to this opposition? Let's explore through a small incident. अपि पाठशाला गन्तुं सिद्धः अस्ति वा? आम् अम्ब, मम पात्रपात्रं ददातु। महान् तव पात्रपात्रम् अत्र अस्ति तत्। धन्यवाद अम्ब, धन्यवाद रमा। अम्ब अपि पाठशालां गन्तुं सिद्धः अस्ति वा? मम सर्वाः सख्यः पाठशालां गच्छन्ति। ताः सर्वाः पठन्ति, लिखन्ति, क्रीडन्ति, गायन्ति। मह्यमपि पाठशाला अतीव रोचते। रमे, अनेकवारं कथितं तुभ्यं यत् त्वं पाठशालां न गच्छेः। अस्माकं कुलं सुप्रसिद्धम्। अस्माकं कुटुम्बे कन्याः न पाठिताः कदापि। एषा न अस्माकं परम्परा। कन्याभिः गृहिणीपदम् एव भूषयितव्यम्। त्वया पाकादिषु सुखकृत्येषु नैपुण्यं सम्पादनीयम्। तत् कथं मम अग्रजस्य पाठशालागमनम् अनुमन्यसे? सुमेधः तु पुत्रः, अस्माकं कुलदीपकः। सः पठेत्, विविधपरीक्षाम् उत्तरेत्, विपुलं धनम् अर्जयेत् खलु सः। वृद्धावस्थायां सः एव एकम् अस्माकम् आश्रयः। तस्मात् सः पाठशालां गच्छेदेव। भवद्भिः दृष्टं वा किम् अभवत्? स्वपुत्रेण वृद्धावस्थायाम् आश्रयकं प्रमाणयन्त्या मातुः कन्यायाः शिक्षायाः विरोधं कुर्वन्त्या च किञ्चिद्भिः शब्दैः सन्तोषं प्रकटयन्त्या मातुः किमिच्छति? परमस्याः विरोधं परिहर्तुं
मातुः द्वे सखे कार्यं कृतवन्तः पश्यत तर्हि मातुः दृष्टिकोणं परिवर्तं वत्वा न इति. Looking at a mother who is opposing her daughter's education while supporting her son's education. This makes us wonder, what does this mother truly desire? To resolve this opposition, the mother is being influenced by two of her friends. Let's see if the mother's perspective will change or not. अयि मेघे त्वं चिरादृश्यसे खलु त्वम् अपि कुशलं ते? जानकी मम सर्वं कुशलमस्ति. एमए परीक्षा प्रथमश्रेण्याम् उत्तीर्ण मया. महाविद्यालये प्राध्यापिकापदमपि स्वीकृतं मया. भवतु सुमेधः कथमसि त्वम्? अहं कुशलः. अहं सप्तमी कक्षां पठामि. शोभनं. रमा कथमस्य कक्षायां पठति? सा पाठशालां न गच्छति. अस्माकं कुटुम्बे कन्यानां पाठनम् अननुमतं खलु. किं? रमा पाठशालां न गच्छति? अयोग्यं खलु एतत्. जानकी यथा सुमेधा बुद्धिमान् तथा रमा अपि बुद्धिमती. सा पाठितव्या एव. मह्यमपि मम मातुः वर्तनं न रोचते. मम भगिनी बुद्धिमती अस्ति खलु. अधुना महानगरेषु सुशिक्षिताः कन्याः महत्त्वपूर्णपदानि भूषयन्ति. तव रमापि कदाचित् विख्याता डॉक्टर भवेत् अथवा प्राध्यापिका भवेत् अथवा यशस्विनी उद्योजिका अपि भवेत्. सा अपि सुमेधः इव तव कुलं भूषयेत्. वर्तमानकाले स्त्रियः विविधक्षेत्रेषु उत्कृष्टं योगदानं प्रदर्शयन्ति. राजनीति, विज्ञानं, साहित्यं, व्यापारं, शिक्षणम् इत्यादिषु स्त्रियः उन्नतिं प्राप्ताः. परं तस्याः विवाहार्थं धनं. धनस्य चिन्ता न कार्या. तस्याः विवाहार्थं धनं सा स्वयमेव अर्जयत्. वृद्धावस्थायां सुमेधः इव सापि तुभ्यं साहाय्यं यच्छेत्. सुपुत्र कुलमेकं भूषयति परं सुपुत्री कुलद्वयं. सुशिक्षिता सुसंस्कृता स्त्री सकलं कुलं संस्करोति. सत्यमेव एतत्. महान् प्रमादः जातः. अधुना अहमपि मम रमां पाठयिष्यामि. एतत् विधिना मातुः दृष्टिकोणं परिवर्तनं कर्तुम् उभे सखे सफलाः अभवन्. यत्र माता रमां पाठशालां पठितुम् आस्थिता. Thus, the two friends have succeeded in changing the mother's perspective, and now Janaki has decided to send Rama to school. स्त्रीणां प्राचीनवस्था ज्ञात्वा आधुनिककाले तासाम् उन्नतिं प्रचालयाम वयम्. Knowing the ancient condition of women, we must now strive to lead them towards progress in the modern age. अतः वक्तुमिच्छामः स्त्रियां सशक्तिं कुर्वन्तु, समाजं प्रगतिं प्राप्नुवन्तु. Empowered women empower society, leading towards progress. तमसो मा ज्योतिर्गमय. Leaving the path of darkness, proceed towards the path of brightness. धन्यवाद.